शुचि पुंडरीकाक्षं बनातु। भगवान श्री गणेश महाराज के लिए ध्यान करें। 10 मिनट आगे आ जाओ, वहाँ तक फूल चावल कैसे? ॐ शशिनेन्द्रो बृहस्रवः शशिनः पूषा विश्ववेदाः शशिन साक्षिर्वर्षणेमि शशिनो बृहस्पतिर्दधातु। ॐ पयोः पृथिव्यां वयो औषधीषु पयो दिव्यान्तरिक्षे पयोधः पयस्पति पृथुषा सन्तु मह्यम्। ॐ विष्णुरराटिमसि विष्णु सनाप्रेषदो विष्णु शूरसि विष्णु दभो असि वैष्णवमसि विष्णवे विष्णवे त्वा। ॐ अग्निर्देवतावतु देवता सूर्यो देवता चन्द्रमा देवता वसु देवता रुद्रा देवता आदित्या देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवतेन्द्रो देवता वरुणो देवता। ॐ द्यौः शान्तिरन्तरिक्षं शान्तिः पृथिवी शान्तिरापः शान्तिरौषधयः शान्तिर्वनस्पतयः शान्तिर्विश्वे देवाः शान्ति ब्रह्म शान्ति सर्वगं शान्तिः शान्तिरेव शान्तिः सम शान्तिरेव। ॐ विश्वानि देवि सवितः।